देवराजसेव्यमानपावनाग्रिपङ्कजं व्याळयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिबृन्दवन्दितं दिगम्बरं कालभैरवं भानुकोटिबास्वरम् भवाब्धि तारकम् परम् नीलकण्ठमीप्सिता त्रिलोचनम् कालकालमम्बुजाक्षमक्ष सूलमाक्षरम् कासिक पुरादिनादकाल भजे सूलटङ्कपासदण्डपाणिमादिकारणम् श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुरादिनादकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवस्थलं स्थितं समस्तलोकविग्रहम् निक्वणन्मनो ज्ञ हेम किङ्किणीलसत्कटिं नासिक पुरादिनादकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममागनासकं कर्मपासमोचकं सुसर्मदायकं विभुं स्वर्णवर्णकेशपास रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनासनं कराळद्रष्टभूषणं कासिका पुरादिनादकालभैरवम्बजे अट्टहास दृष्टिपातनष्टपापजालमुग्रनाशनम् पद्मजाण्डकोसन्ततिं दृष्टिपातनष्टपापजालमुग्रनासनम् अष्टसिद्धिदायकं कपालमालिकाधरं का कासिका भजे भूतसङ्गनायकं विशालकीर्तिदायकम् काशीवासिलोकपुण्यपापसोदकं विभुं नीतिमार्गकोविदं पुरातनं जगत्प्रभुं कासिक का पुरादिनाद भजे कालभैरवाष्टकं पटन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहलोभदैन्यकोपतापनासनं ते प्रयान्ति कालभैरवग्रिसन्निधिं ध्रुवं कासिका पुरादिनादकालभैरवं भजे कासिका पुरादिनादकालभैरवं भजे कालभैरवम् भजे